समप्रभां मृगपते स्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद्भस्ताभिरासेवितां हस्तैश्चक्रगदाशिखेटविशिखां चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। प्रथम चरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदः स्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथम चरित्रजटे विनियोगः। खड्गं चक्रगदेषु चापपरिघां शूलम्बुशुण्डिं शिरः शङ्खं सन्दधतीं करैस्त्रिनयना सर्वाङ्गभूषामिता नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौस्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ओम नमः चंडिकायै। ओम हेममार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुः कथ्यते अष्टमः दिशामय तदुत्पत्तिं विस्तरादतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशशतुर्भवः सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले तस्य पार्यतः सम्यक् प्रजाहोत्रादिपौरुषान् बभूव शत्रुः भूपाः घोराविध्वंसिनस्तदा तस्य ऐरमवद्युद्धमति प्रबलदण्डिनः न्यूनैरवीशतैर्युद्धे घोराविध्वंसिभिर्जितः ततः स्वौनमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलाभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वगृहेतः ततो मृगया व्याजेन हृतसौम्यः स भूपतेः एकाकी वयमारुह्य जगाम गहनं वनं तत्राशुं भद्राक्षीर्यस्यामेयशः प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः एतच्चेतं च विचरंस्तस्मिन् मुनिवराश्रमे सोचिन्त्य तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पूर्वं हीतत् मद्भृत्यैस्तैरसद्भृत्यैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरिवशं जातः कानुभोगानुलक्ष्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुमृत्यं ध्रुवन्त्यर्याभवन्त्यन्यामहीमृताम् असंयमशीलैस्तिः कुर्वद्भिः सर्वं व्ययम् सञ्चितः कोटिदुःखेन क्षयं दोषो गमिष्यति एतच्चान्यतसुखं चिन्तयामास पार्थिवः तत्र लिङ्गाश्रमाभ्यासे वैश्यमेकं ददर्शसः सदृष्टस्तेन कस्तं भो हेतुश्चाग्नियन्त्रकः सशोभदीमकस्मात्त्वं दुर्मनाविव लक्ष्यते इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच सततमस्याः प्रश्रयावनतो नृपम् वैश्योवाच समाधीनां वैश्योऽहमुत्पन्नो धनिनां कुले उत्तरदारे निरस्तश्च धनलोभात् साधुभिः विहीनश्च धनेदारे पुत्रेरादाय मे धनम् वनमप्रावतो दुःखी निरस्तश्चात्मबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रागनीतिस्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेमं किं न साम्प्रतं कर्मदेवस्वस्वृत्ता दुर्वृत्ताः किं मे सुताः राजोवाच ऐर्निरस्तो भानुर्धैः पुत्रदारादिभिर्धनैः वैश्य उवाच एवमेतद्यथा प्राह भवान् स्मरगतं वचः किं करोमि न बध्नामि मम निष्ठुरतां मनः
स्नेहं धनुर्बुद्धिर्यातः पति स्वजनहार्दं च हार्दिके स्वेन निर्धनः किमेतन्नाभिनानानि जानन्नपि महामते यत्प्रेम रावणं चित्तं भीमसे स्वामिपत्नुषु तेषां कृते निःश्वासो धर्मनस्य च जायते करोमि मार्कण्डेय उवाच ततस्तौ सहितो विप्रातं मुनिं समुपस्थितौ समाधीर्णां वैश्वसौ स च पार्थिवसत्तमः कृत्वा तु यथा न्यायं यथा तेन संविदम् उपाविष्टौ तथाकाशे चक्रदुर्गस्य पार्थिवौ राजोवाच भगवत्स्वामहं द्रष्टुम् इच्छामीकं वदस्व तत् दुःखाय अन्मे मनसः स्वचित्ताय तदाम्बिना मम मङ्गलराज्यस्य राज्यं यस्वाखिलेष्वपि जानतोऽपि यथाज्ञस्य किमे तन्विसत्तमम् अयं च निखतः पुत्रे दारिद्र्ये स्तोचितः स्वजने च सञ्चक्रेषु हाते तथाप्यपि एवमेव दृष्टदोषे भवत्वाकृष्टमानसौ तच्छीमे तन्महाभागयन्मोहज्ञानिनोऽपि ममस्य च भवत्येषा विवेकाङ्गस्य मूलता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्मतो विषयगोचरे विषयश्च महाभागयाति चैवं पृथक् दिवान्ताः प्राणिनः केचिदान्तावन्धास्तुता परे केचिद्विवाधारातो प्राणिनस्तुल्यतिष्ठयः ज्ञानिनो मनुजः सत्यं किं कुर्वेनाहि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षीमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्या तथोभयः ज्ञानेऽपि सति पश्येतान् पतङ्गाचुषु कणोषान्तो हात्मीयमानानपि क्षुधा मानुषामनुजः साभिलाषास्तान् पते लोभात् प्रत्युपकाराय विवेकानं पश्यसि तथापि ममतावते मोहगते निपातिताः महामाया प्रभावेन संसारस्थितिकारिणः प्रह्लादकृष्णकार्ये योगिविद्याजगत्पदे महामाया हरितैषा दया संयुज्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृष्णमोहाय महामाया प्रयच्छति तया विसिञ्चते विश्वं जगते चराचरम् सैषा प्रसन्ना वरदारणा भक्तिमुक्तये सा विद्या परमा मुक्तेः हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति अहं भवान् द्रविहीनोत्पन्ना सा कर्मस्याच किं द्विजः यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि ततो ब्रह्मविदाम्बरः ऋषिरुवाच विदिते सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति कालोके सा नित्याभिधीयते योगिनिद्रा यदा विष्णुं जगते कारणीकृते आश्रीयश्रेष्ठभटत्कल्पान्ते भगवान् प्रभुः तदा विश्वरूपो विख्यातौ मधुपेटभु विष्णुकर्मणभूतौ नन्दं ब्रह्माण्डमुद्यतौ स नागेवले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा दावसुरोचोदो प्रस्तुतं च जनार्दनं तुष्टावियोगनिद्रां नामेकाग्रस्थिता विबोधनार्थाय हरे हरिनिद्रापितालयं विश्वेश्वरि जगद्धात्री संहारसारिणी निद्रा भगवति विष्णुरतुलां वेदसप्तभुः ब्रह्मोवाच त्वं स्वाहा त्वं हि वष्टकार स्वरात्मिका सुधातुमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्ययानुचार्या विशेषतः त्वमेव सन्ध्या सावित्री सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा सन्निधिरूपं वे जगतोऽस्याजगन्मये महामाया महाविद्या महामाया महामोहा च भवति महादेवी महासुरी प्राकृते च सर्वस्या गुणत्रया विभाविनी कालरात्रि महारात्रि मोहरात्रिश्च दारुणा त्वं श्री त्वमीश्वरि त्वं ह्रीं त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणदुष्टुण्डी परिघायुधा सौम्या सौम्यातः शेष संविध्यस्तति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यत्किञ्चित् क्वचित् वस्तु तस्या सर्वस्य या शक्तिः सा तं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पात्यादियो जगत् सोऽपि निद्रावसन्नितः कस्त्वं दोतुं महेश्वरः
विष्णुः शारीरग्रहणमहमीशान एव च काले शास्त्रे यतोस्तोतुं शक्तिमान् भवेत् सावं मिथुनं प्रभावे सैवदा निर्देवि संस्तुता मोहयतोद्राधर्षावसु मदगैटभो प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च नियतामस्य हन्तु वेदौ महासुरो ऋषिरुवाच एवं तुदात्मा देवी तामसी तत्र वेदसा विष्णुः प्रबोधनार्थाय निहन्तुं मधुकैटभो नेत्रास्य नासिका बाहुर्दिभ्यः शतोरसं निर्गम्यादर्शने ततो ब्रह्मो व्यक्तजन्मनः कुतस्थौ च जगन्नाथस्तया मुक्तो जनार्दनम् ये कारणविहिशयना ततः सददृशे च तौ मधुकैटभो दुरात्मानाब्धिवीरपराक्रमो ततस्तब्धं युधे भगवान् हरि पञ्चवर्षसहस्राणि बाहुप्रहरणो विभो तावत्प्रादेवनन्मन्तो महामाया विमोहितो उक्तवन्तो रस्मन्तो प्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्यान्वितुष्टो मम बन्धावुहावि किमन्येनावरेणात्र एतावद्धीवृतं मम ऋषिरुवाच वञ्चनाभ्यामिति तदा सर्वमापोमयं जगत् विलोक्याताभ्यां गतितो भगवान् कमलेक्षणः आवां जहिन यत्रोर्विसरेलेन परिप्लुता ऋषिरुवाच तदेत्युक्ता भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जग्ने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावस्या देव्यास्तु भूयः शृणु वदामि ते ॐ